चतुर्थ परिच्छेदः ध्वनेः पंच अर्थाः अस्माभिः अवलोकिताः। दर्पणग्रन्थदृशा द्वौ काव्यभेदौ काव्यप्रकारौ द्वौ ध्वनिः गुणीभूतौ व्यङ्ग्यम्। काव्यप्रकाशकारादिमते काव्ये त्रयः प्रकाराः सम्भवन्ति। उत्तमकाव्यं, मध्यमकाव्यम्, अधमकाव्यम्। वाच्या अर्थापेक्षया यत्र व्यङ्ग्यार्थः चमत्कारशाली वर्तते तत् उत्तमकाव्यम्। व्यङ्ग्यार्थः अस्ति किन्तु वाच्यार्थः एव चमत्कारकारी अस्ति चेत् मध्यमकाव्यम्। व्यङ्ग्यार्थः नास्ति एव, केवलं वाच्यस्तरे किमपि वैचित्र्यं दृश्यते, तत् तृतीयं काव्यम्। अधमकाव्यम् इत्यपि उच्यते। अर्थात् व्यङ्ग्यार्थस्य उत्कर्षापकर्षदृष्ट्या एव काव्ये किञ्चित् ग्रेडिङ्ग् कृतमस्ति, वर्गीकरणं कृतमस्ति। यत्र व्यङ्ग्यस्पर्शः एव नास्ति तत् तृतीयप्रकारकं काव्यम् इति काव्यप्रकाशकारादयः अङ्गीकृतवन्तः। जगन्नाथः उत्तमोत्तमकाव्यम्, उत्तमकाव्यम्, मध्यमकाव्यम्, अधमकाव्यम् इति चत्वारः काव्यभेदाः इति अङ्गीकृतवान्। प्रकारान् अपि सः सम्यक् प्रदर्शितवान्। दर्पणकारः तद्विलक्षणतया कथयति, द्वौ एव भेदौ, ध्वनिः गुणीभूतौ व्यङ्ग्यम्। ध्वनिकाव्यस्य एव उत्तमकाव्यम् इति नाम। वाच्यार्थापेक्षया व्यङ्ग्यार्थस्य उत्कर्षः चमत्कारदृष्ट्या, सहृदय आह्लादकत्वदृष्ट्या। व्यङ्ग्यार्थः अधिकचमत्कारकारी भवति चेत् उत्तमकाव्यम्। व्यङ्ग्यार्थः अस्ति किन्तु गुणीभूतः। गुणीभूतः नाम अप्रधानो जातः। गुणः नाम अप्रधानः। अप्रधानो जातः गुणः। गौणप्रयोगः इत्यादि वयं शृण्मः। गौणप्रयोगः नाम अप्राधान्येन प्रयोगः, मुख्यतया न प्रयोगः, गौणप्रयोगः। गुणः अप्रधानः। गुणीभूतव्यङ्ग्यकाव्यं नाम यत्र व्यङ्ग्यार्थः वाच्यार्थापेक्षया अप्रधानः, वाच्यार्थः एव चमत्कारस्थानः, तद् गुणीभूतव्यङ्ग्यकाव्यम् इति द्वौ एव भेदौ काव्ये अस्य बलम्। ध्वनिकाव्यम् इत्यत्र ध्वनिशब्दः उत्तमकाव्यार्थे अस्ति। अत्र ध्वनिर्गुणीभूतव्यङ्ग्यं चेति द्विधा मतम् इति उक्तवान्। ध्वनिः अत्र सामान्यतः अस्माभिः लोके ध्वनिः नाम व्यङ्ग्यार्थः इत्यस्मिन् अर्थे बाहुल्येन स्वीक्रियते। ध्वनिः व्यङ्ग्यार्थः, किन्तु ध्वन्यते अस्मिन् इति व्युत्पत्त्या उत्तमकाव्यमपि ध्वनिः। पञ्चधा व्युत्पत्तिः अस्माभिः दृष्टा। ध्वनति इति ध्वनिः शब्दः, ध्वननकर्ता। अन्य अर्थव्यञ्जकः शब्दः अपि ध्वनिः। ध्वनति इति ध्वनिः व्यञ्जकः अर्थः। गतः अस्तमर्कः इति वाक्ये वाच्यार्थः यः अस्ति सः सन्ध्यावन्दनं कुरु इत्याद्यर्थानां व्यञ्जकः। तर्हि अर्थः व्यञ्जकः। तर्हि ध्वनति अर्थः, व्यञ्जयति अर्थः एव, अर्थान्तरं व्यञ्जयति। तर्हि अर्थो ध्वनिः। दुर्गालङ्घितविग्रहो इत्यादिषु शब्दः व्यञ्जकः।
दुर्गादिशब्दानां परिवर्तनं कुर्मः चेत् व्यङ्ग्यार्थः न भवति, द्वितीयार्थः न लभ्यते। शब्दपरिवर्तनं क्रियते, पार्वती इति क्रियते चेत्, पार्वते लङ्घितविग्रहो इति क्रियते चेत् द्वितीयार्थः न लभ्यते। तर्हि पार्वती इत्याकारकः अर्थः न प्रधानः, पार्वती इत्याकारक अर्थप्रतिपादनकर्ता दुर्गा शब्दः प्रधानः। पश्यतु, शब्दः व्यञ्जकः, शब्दशक्तिध्वनिः उच्यते। यदि अर्थः एव मुख्यः तर्हि शब्दस्य परिवर्तनं कर्तुं शक्यं स्यात्। गतोस्तमर्कः इत्यत्र तादृशी स्थितिरस्ति। गतः अस्तमर्कः, संध्यावन्दनं कुरु। यातः अस्तं सूर्यः, संध्यावन्दनं कुरु। शब्दपरिवर्तने सत्यपि अर्थस्य तथैव वर्तमानत्वात् व्यङ्ग्यार्थः लभ्यते। अर्थात् गतः अस्तमर्कः इत्यादिषु पदपरिवर्तनं शक्यम्। पदपरिवर्तने कृते सत्यपि व्यङ्ग्यार्थः समानतया लभ्यते। दुर्गालङ्घितविग्रहो इत्यादिषु पदपरिवर्तनं क्रियते चेत् दुर्गालङ्घितविग्रह इति शब्दः अस्ति, विग्रहशब्दं त्यक्त्वा युद्धम् इति शब्दं स्वीकुर्मः चेत् शिवपरकः अर्थः न लभ्यते। विग्रहशब्दस्यैव तावत् सामर्थ्यम्। तर्हि शब्दः व्यञ्जकः, पदपरिवृत्ति असहत्वं शब्दशक्तिमूलध्वनित्वम् इति कथयति कविप्रकाशकः। पदपरिवृत्ति अर्थात् पदपरिवर्तनं, पर्यायशब्दप्रयोगः। पदपरिवर्तनं नाम का अर्थः? पर्यायशब्दप्रयोगः। पर्यायशब्दप्रयोगे कृते सति यत्र व्यङ्ग्यार्थः न लभ्यते तर्हि शब्दस्यैव मुख्यता दृश्यते। शब्दः प्रधानः। सः शब्दः अस्ति चेत् अपरः अर्थः लभ्यते, सः शब्दः नास्ति चेत् अपरः अर्थः न लभ्यते। तर्हि शब्दप्राधान्यं स्फुटम्। शब्दः व्यञ्जकः, तादृशः शब्दः ध्वनिः व्यञ्जकत्वात्। ध्वनतीति ध्वनिः शब्दः, ध्वनतीति ध्वनिः अर्थः, अर्थोऽपि ध्वनिः। गतः अस्तमर्कः इत्यादिषु अर्थः ध्वनिः। पदपरिवर्तनं क्रियतां नाम, किन्तु वाच्यार्थः अन्यमर्थं विद्यते। तर्हि अर्थः प्रधानः। अर्थात् तादृश अर्थप्रतिपादका ये केऽपि शब्दाः स्युः व्यङ्ग्यार्थः लभ्यते। दुर्गालङ्घितविग्रहो इत्यादिषु पार्वती इत्याद्यर्थप्रतिपादकाः ये केऽपि शब्दाः स्वीक्रियन्ते चेत् द्वितीयः अर्थः न भवति। शब्दनामाख्यं स्पष्टः, तस्य शब्दस्यैव महत्त्वमस्ति। कविः तादृशान् शब्दानेव चित्वा श्लोकं विरचितवान्। सर्वदो माधवः पायात् सयो गङ्गावलीधरति इत्यत्र सर्वदो माधवः इत्यस्ति। तत्र सर्वदः श्रीधवः स्वीक्रियते चेत् माधवशब्दत्यागेन श्रीधवः इति शब्दः स्वीक्रियते। सर्वदः श्रीधवः पायाम् इति भवति। विष्णुपरकार्थः सिद्धः, शिवपरकः अर्थः न सिद्धः। सर्वदा उमाधवः इत्यपि आवश्यकम् अस्माकम्। तर्हि सर्वदो माधव इत्याकारकशब्दविन्यासस्य एव अन्यार्थप्रतिपादनसामर्थ्यमस्ति। शब्दः प्रधानः। ध्वनति शब्दः, कदाचित् ध्वनति अर्थः। तस्मात् व्यञ्जकः शब्दोऽपि ध्वनिः, व्यञ्जकः अर्थोऽपि ध्वनिः। ध्वननं ध्वनिः व्यञ्जना व्यापारः। व्यञ्जना वृत्तिः इत्यस्मिन् अर्थे अपि
ध्वनिशब्दप्रयोगः ध्वन्यालोकग्रन्थादारभ्य अस्ति। ध्वन्यते इति ध्वनि, ध्वन्यते अभिव्यज्यते, अभिव्यज्यते कः? व्यङ्ग्यार्थः। व्यङ्ग्यार्थ इत्यस्मिन् अर्थेऽपि ध्वनिशब्दप्रयोगः, व्युत्पत्तिः भिन्नः, ध्वन्यते इति ध्वनि। व्यङ्ग्यार्थस्य अधिकरणम् आश्रयः तस्यापि ध्वनिः इति व्यवहारः। ध्वन्यते अस्मिन् समग्रं काव्यं, समग्रं काव्यं ध्वनि। यथा अस्माकं पूर्वमासीत् श्लोकः, वापीं स्नातुमितो गतास्य न पुनस्तस्याधमस्यान्तिकम् विशेषकृतचन्दनं स्तनतटम् इत्यादि श्लोकः। तत्र प्रतिपदं व्यङ्ग्यार्थः नास्ति, कस्मिंश्चित् स्थले व्यञ्जनसामर्थ्यमस्ति, किन्तु समग्रं पद्यं काव्यमिति स्वीक्रियते। आश्रयः खलु पूर्णतया, आश्रयः। ध्वन्यते अस्मिन्, उत्तमकाव्यं ध्वन्यते अस्मिन् इति व्युत्पत्त्या उत्तमकाव्यं स्वीक्रियते। एतत् भवतां पञ्चधा व्युत्पत्तिप्रदर्शनं लक्ष्मीव्याख्याने अस्ति इति स्मरामि। लक्ष्मीव्याख्याने ध्वन्यालोकग्रन्थादारभ्य एताः पञ्चधा व्युत्पत्तयः प्रसिद्धाः एव। काव्यं ध्वनिर्गुणीभूतव्यङ्ग्यञ्चेति द्विधामतं वाच्यातिशयिनी व्यङ्ग्ये ध्वनिस्तत् काव्यमुत्तमम्। वाच्यातिशयिनी व्यङ्ग्ये, वाच्यात् अधिकोत्कृष्टे व्यङ्ग्ये सति, व्यङ्ग्यार्थे सति तत् ध्वनिः इत्युच्यते, तदेव उत्तमकाव्यम्। तर्हि प्रतिपादनीयः अर्थः यदा व्यञ्जनया प्रतिपाद्यते तदा सः चमत्कारकारी भवति। प्रतिपाद्यः अर्थः व्यञ्जनया उच्यते चेदेव उत्तमकाव्यम् इति भवति। प्रतिपादनीयः अर्थः यदि वाच्यस्तरे उच्यते तर्हि उत्तमकाव्यम् इति न भवति। तस्मात् व्यङ्ग्योत्कर्षापकर्षकारणादेव काव्ये वर्गीकरणं भवति। ध्वन्यालोकग्रन्थे ग्रन्थकारः पुनः पुनः उक्तवान् यत् कविः व्यङ्ग्यार्थप्रतिपादन आदरवान् भवेत् इति कथयति। वाच्यार्थप्रतिपादने श्रद्धालु न, तादृशव्यङ्ग्यार्थः भवेत्। तादृशव्यङ्ग्यार्थप्रतिपादनार्थं यादृश वाच्यार्थः आवश्यकः तादृशवाच्यार्थविन्यासं कुर्यात्। व्यङ्ग्यार्थे पर्यवसानं स्यात्। कवेः काव्यविन्यासानाम् इत्थं भवेत् इति पुनः पुनः लिखति। व्यङ्ग्यस्तरे उच्यमानः अर्थः एव चमत्कारशाली। वाच्यायमानः अर्थः न सुन्दरः। वाच्यायमानः अर्थः शास्त्रग्रन्थे, काव्ये न भवति। शास्त्रग्रन्थे वाच्यायमानः अर्थः सम्यक् भवति। तो तत्र वस्तुस्थितिः प्रतिपाद्यते, काल्पनिकः अर्थः न भवति। शास्त्रग्रन्थे काव्यशैल्या लेखनं क्रियते चेत् न शोभते। पश्यन्तु भवन्तः, शास्त्रग्रन्थे कविताशैली न युज्यते, शास्त्रीयशैली भिन्ना। किन्तु काव्ये शास्त्रवत् सर्वं वाच्यस्तरे प्रतिपाद्यते चेत् आनन्दः एव न भवति कविः श्रोतॄणां।
पठितृयो न दो भिन्नौ एव मार्गौ वाच्यातिशयिनी व्यङ्ग्ये ध्वनिस्तत् काव्यमुत्तमम् नैयायिकादयः व्यञ्जनावृत्तिरपि नास्ति व्यङ्ग्यार्थोऽपि नास्ति इति जपं कुर्वाणः सन्ति तस्मिन् काले आलङ्कारिकाः कथयन्ति यत् यत्र वाच्यार्थापेक्षया व्यङ्ग्यार्थ एव अत्यन्त उत्कर्षशाली भवति तत् उत्तमकाव्यम् नैयायिकादयः तथा कुर्वन्ति व्यङ्ग्यार्थ एव नास्ति व्यङ्ग्यार्थः वाच्यार्थादपि अधिकचमत्कारकारी भवति चेत् उत्तमकाव्यमिति स्वीकुर्मः वैरुध्यं स्पष्टमनुभूयते अभिप्रायः नैयायिकाः अपि व्यङ्ग्यार्थवति काव्ये एव आनन्दमनुभूतवन्तः यत्र व्यङ्ग्यार्थः सम्यक् अस्ति तस्मिन् काव्ये एव सम्यक् आनन्दमनुभूतवन्तः तार्किकाः किन्तु तत् नास्ति इति कथयति एतत् कीदृशम् इति मया पूर्वमुक्तम् कश्चित् भाषणकर्ता ध्वनिवर्धकस्य पुरस्तात् गत्वा मङ्गलश्लोकम् उक्तवान् वागर्थाविव सम्पृक्तौ मङ्गलश्लोकम् उक्त्वा मम जिह्वा नास्ति अथापि किञ्चिदुच्यते मम जिह्वा नास्ति इति कथनेनैव ज्ञायते जिह्वा अस्ति वचो व्याघातः इत्युच्यते एतत् काव्यं सम्यक् अस्ति इति कथयति चेत् व्यङ्ग्यार्थम् अनुभूतवान् किन्तु स्वयम् अनुभूतं व्यङ्ग्यार्थं न अङ्गीकरोति इति आश्चर्यम् ध्वनिकाव्यं प्रदर्शयति वाच्यात् अधिकचमत्कारी व्यङ्ग्यार्थे ध्वन्यते अस्मिन् इति व्युत्पत्त्या ध्वनिर्नाम उत्तमं काव्यम् वाच्यात् अर्थात् अधिकचमत्कारी व्यङ्ग्यार्थः यदा भवति तदा वाच्यादधिकचमत्कारिणी व्यङ्ग्यार्थे ध्वन्यते अस्मिन् इति व्युत्पत्त्या ध्वन्यते अस्मिन् इति व्युत्पत्तिदृष्ट्या ध्वनिः नाम उत्तमं काव्यं भवति भेदौ ध्वनेरपि द्वाउदीरितौ लक्षणाभिधामूलौ अविवक्षितवाच्योऽन्यो विवक्षितान्यपरवाच्यश्च एषः काव्यभेदानुक्तान् अन्ते 5,000 भवन्ति तत्र गणनायाम् एषः स्खलितः तस्मात् वयम् अन्ते अन्ते काव्यभेदे तथा श्रद्धां न कुर्मः 5,000 भेदाः भवन्ति तत्र ग्रन्थकारः एव स्खलितवान् इति व्याख्याकारः सम्यक् प्रदर्शयति वेदगणनायां स्खलनं जातम् 5,000 भेदाः भवन्ति किन्तु प्रारम्भे भेदाः सम्यक् उक्ताः सन्ति तत् कदा स्खलनमुत्पद्यते इति मया उच्यते अग्रे सम्प्रति सम्यक् अस्ति प्राचीनैः काव्यप्रकाशकारादिभिः यथा यथा अङ्गीकृतमस्ति तदेव अत्र ग्रन्थे अस्ति भेदौ ध्वनेरपि द्वाउदीरितौ लक्षणाभिधामूलौ ध्वनेः उत्तमकाव्यस्य पुनः द्वौ भेदौ उदीरितौ द्वौ भेदौ उक्तौ प्रकारद्वयं ध्वनिकाव्यस्य
लक्षण अभिधामूलम् लक्षणामूलः ध्वनिः अभिधामूलः ध्वनिः एवं कल्पयति प्राचीनानां मतं धृतिकारादीनां मतं ध्वनिः गुणीभूतव्यङ्ग्यम् इति काव्यस्य द्वौ भेदौ इमं भेदं विवृणोमि गुणीभूतव्यङ्ग्यभेदः यः अस्ति परं प्रतिपादयति अत्र अभिधामूलध्वनिः लक्षणामूलध्वनिः द्वौ भेदौ लक्षणामूलध्वनेः पर्याय शब्दः अस्ति अविवक्षितवाच्यध्वनि अविवक्षितवाच्यध्वनि अत्र विवक्षितान्यपरवाच्यध्वनि कारिकायामेव अस्ति अविवक्षितवाच्योऽन्यो विवक्षितान्यपरवाच्यश्च पर्याय शब्दः किमर्थं तथा अस्ति ध्वन्यालोपकारः एव एनं शब्दं प्रयुक्तवान् अभिधामूलध्वनिः यः अस्ति तत्र पर्यायशब्दः अस्ति विवक्षितान्यपरवाच्यः विवक्षितः वक्तुम् इष्टः विवक्षितः अन्यपरः अन्य अर्थ अभिमुखः अन्यार्थाभिमुखी अर्थः अन्यपरः विवक्षितश्च अन्यपरश्च वाच्यः यस्मिन् ध्वनौ भवति सः ध्वनिः विवक्षितान्यपरवाच्यः यथा गतोऽस्तमर्कः गतः अस्तमर्कः इत्यत्र सूर्यः अस्तं गतवान् इत्याकारकः यः वाच्यार्थः अस्ति सः एकस्मिन् स्तरे विवक्षितः किन्तु सः संध्यावन्दनं कुरु इत्यादि अर्थपरः इत्यादि अर्थाभिमुखः संध्यावन्दनं कुरु इत्यादि अर्थाभिमुखः स्वयं तस्य प्रतिष्ठा नास्ति किन्तु सः न बाध्यते गतोऽस्तमर्कः इत्यत्र सूर्यः अस्तं प्राप्तवान् इत्याकारको वाच्यार्थः न बाध्यते किन्तु स्वयं तस्य प्रतिष्ठा नास्ति सः व्यङ्ग्याभिमुखी भवति व्यङ्ग्यमर्थं निष्पाद्य तूष्णीं तिष्ठति विवक्षितः अन्यपरश्च अपर अर्थाभिमुखः वाच्यः भवति यस्मिन् ध्वनौ सः ध्वनिः बहुव्रीहि समासः विवक्षितः अन्यपरश्च वाच्यः यस्मिन् सः विवक्षितान्यपरवाच्यः अभिधामूलध्वनिः लक्षणामूलध्वनेः पर्यायशब्दः तेन प्रयुक्तः अविवक्षितवाच्यः लक्षणास्थले कुत्रचित् वाच्यार्थः इष्टः अस्ति वा वक्तुः लक्षणास्थले वक्तुः इष्टः नास्ति अत एव बाध्यते बाधितो भवति लक्षणास्थले वाच्यार्थः अत एव मुख्यार्थबाधे लक्षणेव तथा उक्तम् मुख्यः अर्थः वाच्यार्थः बाध्यते तत्र अर्थात् सः अविवक्षितः अविवक्षितः वाच्यः यस्मिन् ध्वनौ सः ध्वनिः अविवक्षितवाच्यध्वनिः अर्थात् लक्षणामूलध्वनिः अभिधामूलध्वनिः इति शब्दस्य कः अर्थः
अभिधा वाच्यार्थं यदा प्रतिपादयति तदा ततः परमेव साक्षात् परमेव व्यङ्ग्यार्थः लभ्यते चेत् अभिधामूलध्वनिः। लक्षणामूलध्वनिः नाम कविः वाक्यं प्रयुङ्क्ते वाच्यार्थः बाध्यते लक्षणावृत्तिः लक्ष्यमर्थं प्रतिपादयति लक्ष्यार्थप्रतिपत्त्यनन्तरं व्यङ्ग्यार्थः स्वीक्रियते चेत् लक्षणामूलध्वनिः। लक्षणव्यापारानन्तरं व्यङ्ग्यार्थः लभ्यते चेत् लक्षणामूलध्वनिः। यथा गङ्गायां घोषः। गङ्गायां घोषः इत्यत्र गङ्गाजलप्रवाहरूपी मुख्यार्थः बाध्यते। गङ्गातीरे घोषः इत्याकारकः लक्ष्यार्थः स्वीक्रियते। लक्ष्यार्थस्वीकारानन्तरं शीतत्वपावनत्वादयः व्यङ्ग्यार्थाः उन्मीलन्ति। तर्हि लक्षणावृत्तेः कार्यानन्तरं व्यञ्जनाकार्यं लक्षणामूलध्वनिः। लक्षणामूलध्वनिः तत्र वाच्यार्थः इष्टः नास्ति, अविवक्षितवाच्य लक्षणामूलध्वनिः। अभिधामूलध्वनिः विवक्षित अन्यपरवाच्यः। वाच्यार्थः विवक्षितः किन्तु सः अन्यपरः। वाच्यार्थः न बाध्यते। गतोऽस्तमर्कः वाच्यार्थास्वामिः न बाध्यते। सूर्यः अस्तं गच्छन् अस्ति इति वास्तवं, बाधा नास्ति, किन्तु सः स्वप्रतिष्ठः नास्ति, पराभिमुखः व्यङ्ग्याभिमुखः। व्यङ्ग्यमनुसृत्य गच्छति, स्वयं सः न श्रेष्ठः, स्वयं न सुप्रतिष्ठितः। अन्यपरवाच्यः, अन्यपरः विवक्षितः पुनः अन्यपरः। लक्षणात्र नास्ति। अभिधा वाच्यार्थं प्रतिपादितवती, वाचार्थज्ञानानन्तरं व्यङ्ग्यार्थस्वीकारः अभिधामूलध्वनिः। तर्हि उत्तमकाव्ये अभिधामूलध्वनिः लक्षणामूलध्वनिः इति प्रधानो प्रकारः। अभिधामूलध्वनिः लक्षणामूलध्वनिः। अभिधामूलध्वनेः प्रकारः परमुच्यते अत्र ग्रन्थे। तथा पश्यामः परम्। अस्याः कारिकायाः अर्थं कथं विवृतवान् अयम्? तत्र अविवक्षितवाच्यो नाम लक्षणामूलो ध्वनिः। लक्षणामूलध्वनिः अस्ति गङ्गायां घोषः इत्यादि, तत्र वाच्यार्थः न विवक्षितः। अविवक्षितवाच्यः सः लक्षणामूलध्वनिः। लक्षणामूलत्वादेव अत्र वाच्यम् अविवक्षितं बाधितस्वरूपं स्पष्टं लिखितम्। लक्षणामूलध्वनिः इत्यनेनैव ज्ञायते अत्र वाच्यार्थः बाधितः, वाच्यार्थः न विवक्षितः भवति। विवक्षितान्यपरवाच्यस्तु अभिधामूलः। विवक्षितः किन्तु अन्यपरः, अन्याभिमुखः, अन्यानुसारी, अन्य अर्थाभिमुखः। अन्यार्थः कः? व्यङ्ग्यार्थः। गतोऽस्तमर्कः सूर्यास्तं प्राप्तः इति वाच्यार्थः। वाच्यार्थः स्वयं न प्रतिष्ठितः, संध्यावन्दनं कुरु इत्यादि अर्थाभिमुखः। संध्यावन्दनं कुरु इति अर्थस्य स्फुरणानन्तरमेव श्रोतुः आकाङ्क्षा पूरिता भवति। तावत्पर्यन्तं विरामः न भवति। तदेव ज्ञायते वाच्यः स्वप्रतिष्ठितः तत्र नास्ति। व्यङ्ग्यानुगामी वाच्यार्थः। विवक्षितः किन्तु अन्यपरः। अभिधामूलध्वनिः। अभिधामूलध्वनिः इति शब्दस्य को अर्थः? अभिधा एव मूलं यस्य।
औपविदावृत्तिः यदा वाच्यार्थं प्रतिपादयति ततः साक्षादेव व्यङ्ग्यार्थः स्वीक्रियते, लक्षणाप्रवेशः अत्र नास्ति। अत एव अत्र वाच्यं विवक्षितम्। अभिधा मूलध्वनिः नाम वाच्यार्थः अत्र व्यञ्जकः, वाच्यः विवक्षितः, वाच्यार्थ एव अत्र व्यञ्जकः। घटोत्स्थमर्कः इति सम्यक् उदाहरणं, वाच्यार्थ एव व्यञ्जयति अन्यमर्कः, तस्मात् व्यञ्जकः अर्थः इष्टः वस्तुः। अन्यपरं नाम किं? व्यङ्ग्यनिष्ठं। स्पष्टं, व्यङ्ग्यनिष्ठम् अन्यपरम्, व्यङ्ग्याभिमुखत्वम् इत्यर्थः। व्यङ्ग्ये वाच्यार्थस्य विरामः भवति, तावत्पर्यन्तं वाच्यार्थः किञ्चित् प्रवर्तमान एव तिष्ठति। वक्तुः श्रोतुश्च आकाङ्क्षा पूरिता न भवति, इच्छा न पूर्यते व्यङ्ग्यार्थप्राप्तिपर्यन्तम्। अत्र हि वाच्योऽर्थः स्वरूपं प्रकाशयन्नेव व्यङ्ग्यार्थस्य प्रकाशकः। अभिधामूलध्वनिस्थले वाच्यार्थः बाधितः न भवति, स्वरूपं प्रकाशयन्नेव व्यङ्ग्यार्थस्य प्रकाशकः भवति वाच्यार्थः। अर्थात् वाच्यार्थः सम्यक् तत्र उत्पद्यते, दृश्यते, बाधितः न भवति, तथा अबाधमानः सन् दृश्यमानः सन्नेव अन्यमर्थं दर्शयति। अभिधामूलध्वनिस्थले यथा प्रदीपो घटस्य, प्रदीपः अपि तथैव। प्रदीपः यदा ज्वलति, प्रदीपः नाम उत्कृष्टः दीपः, प्रकृष्टः दीपः प्रदीपः। प्रदीपः कीदृशः भवति? प्रदीपः यदा ज्वलति तदा आत्मानं प्रकाशयन्नेव, स्वं दर्शयन्नेव पदार्थान्तरं प्रदर्शयति। स्वम् आच्छाद्य अन्यं पदार्थं न प्रदर्शयति दीपः। दीपः ज्वलति चेत् दीपः अपि दृश्यते अस्माकं, पदार्थः अपि दृश्यते। एवं वाच्यार्थः आत्मानं सम्यक् दर्शयन् व्यङ्ग्यार्थं प्रदर्शयति। घटोत्स्थमर्कः इत्यत्र स्पष्टम्, वाच्यार्थः बाधितः न भवति। प्रदीपः घटस्य यथा प्रकाशकः तथा अत्र वाच्यार्थः आत्मानं प्रदर्शयन्नेव व्यङ्ग्यस्य अर्थस्य प्रकाशकः भवति। अभिधामूलस्य बहु विषयतया पश्चान्निर्देश। तदा कश्चित् चिन्तितवान्, ओ आत्मानं प्रकाशयन् वाच्यार्थः स्वं प्रदर्शयन्नेव अर्थान्तरं द्योतयति। ब्यूटिफुल् अस्ति। तर्हि भवान् विस्तरेण सम्प्रति शीघ्रं वर्णयतु, अस्माकं श्रोतुं महती इच्छा उत्पन्ना चेत् न भवति। भवतः कुतूहलं भवान् किञ्चित् स्थगयति। श्रवणेच्छा तव उत्पन्ना अस्ति इति स्वागतार्हः, किञ्चित् स्थगयतु। अभिधामूलध्वनेः संसारः महान् अस्ति, कुटुम्बं महत्। तस्याः सामग्र्येण वर्णनम् इदानीं शीघ्रं न शक्यते। लक्षणामूलध्वनेः कुटुम्बं यदस्ति तत् हिन्दुकुटुम्बवत्, लघुकुटुम्बं भवति। तस्य वर्णनं शीघ्रं वयम् इदानीं कुर्मः। सूची कटाहन्यायः इत्युच्यते खलु, न ज्ञायते वा भवद्भिः? सूची कटाहन्यायः। कश्चित् लोहकारः आसीत्, तस्य पुरस्तात् कश्चित् गत्वा बृहत् भाण्डद्वयं निर्मातुम् आर्डर् दत्तं। बृहत् पात्रद्वयम्।
आर्डर् दत्तवान्, अड्वान्स् अपि प्रदत्तवान् किञ्चित् धनं। तस्मिन् काले अन्यः आगत्य सः उक्तवान्, मम 5 सूच्यः आवश्यकः, 5 सूच्यः आवश्यकः इति। तदा सः लोहकार किं कृतवान्, सूचीं पूर्वं निर्मितवान्। कटाहं बृहत् भाण्डं परं निर्मितवान्। किमर्थं? भाण्डं कर्तुं महान् कालः आवश्यकः, सूचीया शीघ्रं कर्तुं अर्धघण्टाभ्यन्तरे समाप्तं। तत् पूर्णतया तत् कार्यं समाप्य भाण्डकार्यं सः प्रारभते। अल्पश्रमेण स्वल्पकालेन कर्तुं यत् शक्यमस्ति तत् पूर्वं क्रियते। महान् कालः आवश्यकः चेत्, सप्ताहपर्यन्तम् आवश्यकः चेत् तत् किञ्चित् परं क्रियते। अस्माकमपि तथैव भवति। सूची कटाहन्यायः इति उच्यते। सूची नाम सूची, कटाः नाम बृहत् पात्रम्। अभिधामूलस्य ध्वनेः इत्यर्थः बहु विषयतया, तस्य विषयः महान् अस्ति इति कारणात् तस्य पश्चात् निर्देशः, पश्चात् विवरणं भवति, परं तस्य विवरणं भवति। इदानीं तर्हि लक्षणामूलत्वम् अविवक्षितवाच्यस्य लक्षणामूलध्वनेः पूर्वं वर्णनं भवति, पूर्वं प्रतिपादनं करोमि इति ग्रन्थकारः कथयति। अर्थात् तत्र यः क्रमः अस्ति, आर्डर् 1 by 1 इति क्रमम् उल्लङ्घ्य कथयति। उल्लङ्घने स्वारस्यमस्ति। अविधामूलध्वनेः प्रकाराः नाना सन्ति, तस्य महान् संसारः अस्ति। तस्य परं प्रतिपादनमेव साधु भवति। अस्य तु द्वौ एव भेदौ, महान् द्वौ चत्वारः वा भेदः, समाप्तम्। भेदाः न सन्ति अस्य। अविवक्षितवाच्यस्य भेदौ आह, द्वौ एव भेदौ। अर्थान्तरं संक्रमिते वाच्येत्यन्तं तिरस्कृते अविवक्षितवाच्योऽपि ध्वनिर्द्वैविध्यम् ऋच्छति। इदानीम् अस्माभिः किं स्वीकरणीयम्? यत्र यत्र लक्षणा अस्ति तत्तदुदाहरणं स्वीकरणीयम्। लक्षणापि कीदृशी स्यात्? प्रयोजनवती लक्षणा। प्रयोजनवती लक्षणा यत्र अस्ति केवलं तत्र व्यङ्ग्यार्थः भवति लक्षणास्थले। रूढिमूललक्षणास्थले व्यङ्ग्यार्थः न भवति। यथा कलिङ्गः साहसिकः। कलिङ्गः साहसिकः इत्यत्र व्यङ्ग्यार्थः अस्ति वा? कलिङ्गः साहसिकः, तद्देशवासी साहसिकः, अन्यार्थः कः? तद्देशवासी साहसिकः इत्याकारकार्थस्तु लक्ष्यः। परं कः अर्थः लभ्यते? कोऽपि अर्थः नास्ति। रूढिमूललक्षणास्थले व्यङ्ग्यार्थः न भवति। एतत् स्मरतु, परीक्षायाम् एतद् भवति। रूढिमूललक्षणास्थले व्यङ्ग्यार्थः न भवति। प्रयोजनवती लक्षणा या भवति तत्र व्यङ्ग्यार्थः भवति। गङ्गायां घोषः, गङ्गायां घोषः, गङ्गातीरे घोषः इति लक्ष्यार्थः। गङ्गातीरे घोषः इत्याकारके अर्थे प्राप्ते सति शीतत्वपावनत्वादय अर्थाः स्फुरन्ति फलरूपेण, प्रयोजनरूपेण। ते व्यङ्ग्याः। तस्मात् अस्मिन् प्रसङ्गे
फललक्षणा प्रयोजनवती लक्षणा इति या अस्ति सा स्वीक्रियते। तस्मिन् स्थले किं भवति, लक्षणायाः किञ्चित् प्रकारद्वयम् अनुभूयते। कदाचित् अर्थान्तरसङ्क्रमणं, कदाचित् वाच्यार्थस्य अत्यन्तं बाधः, वाच्यार्थस्य पूर्णतया तिरस्कारः, कदाचित् वाच्यार्थस्य अन्यार्थपरिणाम, अन्यार्थरूपेण परिणति, अन्यार्थरूपेण किञ्चित् परिवर्तनं, कन्वर्षन् द्विधा अनुभूयते। अर्थान्तरे अर्थान्तरं संक्रमिते वाच्ये अत्यन्तं तिरस्कृते, वाच्ये अर्थे अर्थान्तरं संक्रमिते सति, अर्थान्तरं प्राप्ते सति, अर्थान्तररूपेण परिवर्तिते सति, अथवा अपि च अत्यन्तं तिरस्कृते सति वाच्यार्थे अविवक्षितवाच्यः अर्थात् लक्षणामूलः ध्वनिः द्वैविध्यं रुच्यते, द्वैविध्यं प्राप्नोति, द्विप्रकारत्वं लभते, द्विधा भवति। तस्य अर्थं वयं परम पश्यामः, पूर्वं श्लोकं पश्यामः, तेन स्पष्टं ज्ञायते। पूर्वं विवरणं क्रियते चेत् न ज्ञायते, शीघ्रं न ज्ञायते। इदानीम् अर्थान्तरसङ्क्रमणम्, अन्य अर्थं प्रति सङ्क्रमणं भवति, अन्यार्थरूपेण परिणामं प्राप्नोति वाच्यार्थः कदाचित्, तस्यापि वयं मुख्यार्थपादः इति व्यवहारामः। तत् कथम् इति प्रदर्शयति। कश्चित् श्लोकः अस्ति, कदली कदली करवः करवः करिराजकरः करिराजकरः भुवनत्रितयेऽपि बिभर्ति तुलाम् इदमूरु युगं न च मूरु दृशः। कदली कदली करवः करवः करिराजकरः करिराजकरः भुवनत्रितयेऽपि बिभर्ति तुलाम् इदमूरु युगं न च मूरु दृशः। कस्य एतत् पद्यम् इति न ज्ञायते। त्रोटकच्छन्दः इति, त्रोटकच्छन्दसि इदं पद्यं विरचितमस्ति। त्रोटकच्छन्दसि क्रियमाणे पद्ये पादस्य अन्ते विसर्गः न भवेत्। छन्दसि एवं नियमः नास्ति, किन्तु छन्दसः गतिः अस्ति, तत्र किञ्चित् बाधं जनयति विसर्गः, पादस्य अन्ते अस्ति। पठन्तु भवन्तः। कदली कदली करवः करवः करिराजकरः करिराजकरः भुवनत्रितयेऽपि बिभर्ति तुलाम्, सम्यक् गच्छति, इदमूरु युगं न च मूरु दृशः। एकम् अक्षरं वर्धते इव भवति पठनकाले। इदमूरु युगं न च मूरु दृशम्, यस्य सम्यक् गच्छति, गतिः सम्यक् भवति। विसर्गः न भवेत्। किं? स्यात्, प्रसन्नरागः स्यात्, न ज्ञायते। कस्य इति मया न ज्ञायते पद्यम्। प्रसन्नरागम् इति काव्यम्, रामायण सम्बन्धि काव्यं प्रसन्नराघवम्। ऊरुयुगं चमूरु दृशः।
चमू नाम ज्ञायते वा? चमू भवद्भिः चमू, कश्चित् मृगः चमू, मृगभेदः। चमू चम्वाः उर्वी दृक् विस्तृतनेत्रं यस्याः अस्ति सा। चम्वाः इव ऊरुदृक् यस्याः अस्ति। उरु नाम महत्। अतएव भूमिः उर्वी, उरुः महान्। ऊरुः इति शब्दस्य स्त्रीलिङ्गे उर्वी इति रूपम्। चमूरुदृक्, चमूरुदृशः, मृगवत् विशालनेत्रयुक्तायाः कस्याश्चित् सुन्दर्याः इत्यर्थः। इदम् ऊरुयुगम्, इदम् ऊरुद्वयम्, अङ्कद्वयम्, अङ्कभागायम् ऊरुद्वयम् भुवनत्रितये अपि, त्रिषु लोकेषु अपि, लोकत्रये अपि तुलां सादृश्यं न बिभर्ति न धारयेत्। अर्थात् अस्याः सुन्दर्याः ऊरुद्वयं यदस्ति तस्याः सादृश्यं त्रिषु लोकेषु कुत्रापि नास्ति। निरुपमम् ऊरुयुगम्, अनुपमम् ऊरुद्वयम् अस्याः। कथम् इति सः पूर्वार्धेन प्रदर्शितवान्। कदली कदली, कदलीवृक्षः यः अस्ति सः कदली, कदलीवृक्ष एव। रम्भोरुः इत्यादि शब्दप्रयोगः क्रियते। रम्भोरुः, रम्भा कदलीवृक्षः। रम्भा इव ऊरुः यस्याः अस्ति सा। रम्भोरुः कदली वा कदली, कदलीवृक्षे सादृश्यं प्राप्तुम् अनफिट् अस्ति इत्यर्थः। करभः, करभः, करभः नाम हस्तस्य अयं भागः, करभः। इमं भागं पश्यन्तु, अस्माकं पादः यथा भवति तथैव वर्तते। करभः, करभः करभः एव तद्वदस्ति इत्यपि वक्तुं न शक्यते। आकृतिः इत्थमस्ति। करभः करभः एव। करिराजकरः, करिराजकरः, करिराजः गजराजः, करी गजः, तस्य करः शुण्डादण्डः, करिराजशुण्डादण्डः एव। सादृश्यं प्राप्तुम् अयोग्यः। कदली कदली, करवः करवः, करिराजकरः करिराजकरः। भुवनत्रितयेऽपि न बिभर्ति तुलां। त्रिषु भुवनेषु, त्रिषु लोकेषु, भूलोके, पाताललोके, स्वर्गलोके कुत्रापि न बिभर्ति तुलां। तुलां नाम सादृश्यं। तुलां न बिभर्ति, न धारयेत्। तत् चमूरुदृशः सुन्दर्याः इदम् ऊरुयुगम्, इदम् ऊरुद्वयं सादृश्यं न धारयेत्। सादृश्यमेव नास्ति अस्याः। एवं वर्णने क्रियमाणे लक्षणामूलध्वनेः समन्वयः कथमस्ति? लक्षणास्ति अत्र। कदली कदली इत्यस्ति खलु। कदली इति पूर्वं प्रयोगः यदा भवति तदा सामान्य कदली स्वीक्रियते। सामान्य कदली, कदली कदली इति स्वीक्रियते। अर्थान्तरपरिणता कदली स्वीक्रियते। अर्थात् जाड्यत्वादिधर्मयुक्ता कदली। द्वितीयतः कदली इति शब्दस्य उच्चारे
अभिप्रायः भिन्नः अस्ति वक्तुम्। तथा भवति खलु। कदली कुत्सितत्वादिधर्मयुक्ततया द्वितीयकदलीशब्दः भवति। प्रथमकदलीशब्दः अस्ति सामान्यतः स्वीकृतः। कदली सादृश्यं प्राप्तुम् अत्यन्तम् अनफिट् इत्यादि रूपेण द्वितीयकदलीशब्दस्य अर्थः भवति। तस्य मुख्यार्थः बाधितो भवति। तर्हि कदली इति शब्दः द्वितीयकदलीशब्दः यः अस्ति सः स्वकीयमुख्यार्थे बाधितः अपि सन् कुत्सितत्वादिधर्मविशिष्ट कदली इत्यस्मिन् अर्थे परिणतः, परिवर्तनं प्राप्तः। अर्थान्तरसङ्क्रमणं नाम अन्यस्मिन् अर्थे सङ्क्रमणं जातं, ट्रान्स्फर् जातम्। कदलीवृक्षत्वं तिष्ठति किन्तु धर्मः भिन्नो भवति। कदली वा कदली वा इति स्वीकारे सामान्यतः एव स्वीकारः। कदली करवः सर्वत्र तथैव अन्वयः। करिराजकरः वा करिणः शुण्डादण्डः वा शुण्डादण्डः काठिन्यादि धर्मयुक्तः कुत्सितः इत्यर्थः। कृष्णवर्णात्मकः पुनः कुत्सितः कदलीदण्ड। करिराजकरः वा करिराजकरः एव, अन्यः न भवति इत्यर्थः। द्वितीयकदलीशब्दः, द्वितीयकरवशब्दः, द्वितीयकरिराजशब्दः अर्थान्तरपरिणामेन अनुभूयते। कुत्सितत्वरूप अर्थान्तरपरिणामं प्राप्य अस्माभिः स्वीक्रियते। करिराजकरः अतएव एषः उक्तवान् अग्रे पश्यामः।